अहं सर्वदा चिन्तयामि मुंबई जनानां कृते पाचकस्य कृते शाकानि कुतः आगच्छति इति पश्यतु। एतत् स्थानं कुर्ला लोकमान्य तिलक रेलवे स्टेशन समीपे अस्ति। अत्र पश्यतु अत्र बिंडिकाः दृश्यते, बहूनि सस्यानि सन्ति एव अत्र पश्यतु। कुर्ला रेलवे स्टेशन समीपे एव अत्र रेल स्थानकम् अस्ति, किन्तु अत्र तु बिंडिकाः दृश्यते, बहूनि बिंडिकाः अस्ति एव। इदानीं किञ्चित् एतद् अभवत्, किं वदामि, एतत्तु इदानीं वृष्टिः अतिवृष्टिः अभवत्, अतः मिण्डिकः न्यूनम् अभवत् इति एकः उक्तवान् मां। बट् किन्तु पश्यतु बहूनि मिण्डिकः सन्ति एव, इतः एव अस्माकम् आपणे मिण्डिकः आगच्छन्ति। एकं स्थानमेव, तादृशं बहूनि स्थानानि सन्ति इति अहं चिन्तयामि, किन्तु सर्वत्र पश्यतु मिण्डिकः सन्ति। मिण्डिकानां द्वितीयनामम् अस्ति गण्डमूला इति, संस्कृतनामम् अस्ति पिताली तिन्दिशा, संस्कृतनाम एव मिण्डिकानां कृते, किन्तु सार्वजनिकपदं तु मिण्डिका एव, हिन्दीमध्ये मिण्डिका इति वदति, बिण्डी इति वदति जनाः, आङ्ग्लेयभाषायां लेडीस् फिङ्गर्, ओक्रा इति अपि जनाः वदन्ति, मलयाळभाषायां तमिळ् भाषायां वेण्डक्का वेण्डक्याय् वेण्डक्या इति वदति। तस्य पुष्पं पश्यतु बहु सम्यक् एव, बहु सम्यक् रीत्या ते अत्र पालनं कृतवन्तः। अधिकवृष्टिः अभवत् अतः एव सस्यानि नाशः अभवत् इति एकः उक्तवन्तः। तादृशम् अत्र सर्वत्र मरीचिका, अनन्तरं रक्तफलं सर्वत्र अत्र मुम्बैनगर्यामेव जनाः अत्र आरोपणं कृत्वा, तेषां पालनं कृत्वा आपणे ते क्रयविक्रयणं कुर्वन्ति। धन्यवादः। प्रसादः लोकमान्य तिलक रेलवे स्टेशन् परिसरतः कुर्ला।